सर्वेभ्यः सर्वेभ्यः अष्टाध्यायी पारायणाभ्यासः इति कक्षार्थं स्वागतं व्याहरामि। कक्षायाः प्रारम्भं अधुना कुर्मः। येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः अष्टाध्यायी कक्षायां स्वागतम्। अद्य अस्माकं मध्ये व्याकरणविदुषी नमना भगिनी अस्ति. So we have Namana Bhagini with us, who is Vyoma Vyakarana scholar, and she works full time for Vyoma. Next week and the following week, myself and Amogha, we may be traveling. And because we are traveling and we may not have internet connection at that place. So we are trying to introduce Namana, so the classes will not be affected. Namana is a Vyakarana scholar who has taught Vyakarana Shastra for more than 5 years. So the classes will not be affected, the classes will continue. But Namana Bhagini will be teaching. In case we are unable to log in for some reason, we are not there. So I just want to introduce Namana Bhagini. She is on my screen. Just she is next to me. So just as a this one, after I teach few sutras, last 20 sutras, I will give to her so that she also understands how this is done. Idanim prathamam asmabhihi kim kartavyam atra ashtadhyayi.com sutra parayanam iti atra asti. Ashtadhyayi parayanam iti atra asti. Tad svikritya सूत्र तत्र तृतीयाध्याये तृतीयपादे आगत्य एवं आरब्धव्यम्। इदानीम् एकः पैनलिस्ट कः अत्र अद्य? विहान, आर यू देयर? I'm Sarasmi. अस्तु। अथ अष्टाध्यायी सूत्रपाठे तृतीयाध्याये तृतीयः पादः। अथ पाणिनीय सूत्रपाठे तृतीयाध्याये तृतीयः पादः। अथ पाणिनीय सूत्रपाठे तृतीयाध्याये तृतीयः पादः। विहान अनुवदतु। इच्छा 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 अप्रत्ययात् अप्रत्ययात् गुरोश्च हलः गुरोश्च हलः गुरोश्च हलः षड्विदादिभ्योऽङ् षिद्भिदादिभ्यों षिद्भिदादिभ्यों चिन्ति पूजि कथि चिन्ति पूजि कथि चिन्ति पूजि कथि चर्चश्च कुम्भिचर्चश्च कुम्भिचर्चश्च सकारमुक्तवान् चर्चश्च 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 आश्चोपसर्गे आतश्चोपसर्गे आतश्चोपसर्गे न्यासस्वन्थोयुच् न्यासश्रन्थो युच न्यासश्रन्थो युच रोगाख्यायाम् रोगाख्यायां रोगाख्यायां बहुलम् न्वुल्बहुलं न्वुल्बहुलं संज्ञायां संज्ञायां
शाख्यान विभाषाख्यान विभाषाख्यान परिप्रश्नयोरिञ्च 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 पर्यायार्हण पर्यायार्ह पर्यायार्ह तत्र पर्यायार्हण खलु पर्यायार्हण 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 पर्यायार्ह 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 ऋणोत्पत्तिषुण्वुच् ऋणोत्पत्तिषण्वुच ऋणोत्पत्तिषण्वुच आक्रोशे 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 नयनिः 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 कृत्यलुटो बहुलम् कृत्यल्युटो बहुलं कृत्यल्युटो बहुलं पुंसके भावेक्तः नपुंसके भावेक्तः नपुंसके भावेक्तः लुट् च ल्युच्च ल्युच्च कर्मणि च येन संस्पर्शात् कर्मणि च येन संस्पर्शात् कर्मणि च येन संस्पर्शात् कर्तुशरीरसुखम् कर्तुशरीरसुखं कर्तुशरीरसुखं करणाधिकरणयोश्च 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 पुंसि संज्ञायाङ्घः प्रायेण पुंसि संज्ञायाङ्घः प्रायेण पुंसि संज्ञायाङ्घः प्रायेण गोचरसञ्चरवः व्रज गोचरसञ्चरवः व्रज गोचरसञ्चरवः व्रज व्यजापणनिगमाश्च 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 अवेतृस्त्रोर्घै अवेतृस्त्रोर्घन् अवेतृस्त्रोर्घन् हलश्च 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 अध्यायन्याय उद्याव न्यायोद्याव अध्यायन्याय अध्यायन्यायोद्याव अध्यायन्यायोद्याव संहाराधार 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 आवयाश्च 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 संहाराधारावयाश्च संहाराधारावायाश्च संहाराधारेवायाश्च. So after where there is a dirgha, the dirgha is not seen in the scripture, but it is there in the sutra. What is there in the sutra, red color, we have to take it. Adhyayanyayodhyav Adhyayanyayodhyav अध्यायन्यायोद्याव अध्यायन्यायोद्याव संहाराधारवयाश्च संहाराधारावायाश्च संहाराधारावायाश्च उदङ्कोन्दके उदङ्कोनुदके उदङ्कोनुदके जालमानायः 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 खनोघ च खनोघ च खनोघ च ईषद्दुःसुषु
ईषद्दुःसुषु ईषद्दुःसुषु कृच्छ्रा कृच्छ्रार्थेषु खल् कृच्छ्रार्थेषु खल् कृच्छ्रार्थेषु खल् कर्तृकर्मणश्च भूक्रिया कर्तृकर्मणोश्च भूक्रियोः आतो युच् आतो युच छन्दसि गत्यर्थेभ्यः छन्दसि गत्यर्थेभ्यः अन्येभ्योऽपि दृश्यते वर्तमानसामीप्ये वर्तमानवद्वा वर्तमानसामीप्ये सुलभमस्ति पूर्णमदानम् आशंसायां भूतवच्च आशंसायां भूतवच्च क्षिप्रवचने लृट् क्षिप्रवचने लृट् आशंसावचने लिङ् आशंसावचने लिङ् नानद्यतनवत् नानद्यतनवत् प्रबन्धसामीप्ययोः क्रियाप्रबन्धसामीप्ययोः भविष्यति मर्यादा भविष्यति पुनः वदतु भविष्यति मर्यादावचने वरस्मिन् मर्यादावचने वरस्मिन् कालविभागे चानहोरात्राणाम् कालविभागे चानहोरात्राणां कालविभागे चानहोरात्राणां परस्मिन् विभाषा परस्मिन् विभाषा लिङ्निमित्ते क्रियातिपत्तौ लिङ्निमित्ते भूते च वोताप्योः गर्हायां लडपि जात्वोः गर्हायां लडपि जात्वोः विभाषा कथमिलिञ्च विभाषा कथमिलिञ्च निवृत्ते लिङ्लृटौ किं वृत्ते लिङ्लृटौ अनवक्लिप्त्यमर्षयोः अकिं वृत्तेऽपि किङ्किलास्त्यर्थेषु लृट् किङ्किलास्त्यर्थेषु लृट् जातु यदोर्लिङ् यच्च यत्रयोः गर्हायाञ्च चित्रीकरणे च शेषे लृडयदौ
शेषे दृढयदौ उताप्योः समर्थयोर्लिङ् उताप्योः समर्थयोर्लिङ् उताप्योः समर्थयोर्लिङ् कामप्रवेदने कच्चिति कामप्रवेदने कच्चिति कामप्रवेदने कच्चिति सम्भावनेलमिति चेत् संभावनेलमिति चेत् संभावनेलमिति चेत् सिद्धाप्रयोगे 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 विभाषा धातौ विभाषाधातौ विभाषाधातौ सम्भावनवचने यदि संभावनवचने यदि संभावनवचने यदि संभावना करेक्ट संभावनवचने यदि संभावनवचने यदि संभावनवचने यदि हेतुहेतुमतोर्लिङ् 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 इच्छार्थेषु लिङ्लोटौ इच्छार्थेषु लिङ्लोटौ इच्छार्थेषु लिङ्लोटौ समानकर्तृकेषु तुमुन् समानकर्तृकेषु तुमुन् समानकर्तृकेषु तुमुन् लिञ्च लिङ्च इच्छार्थेभ्यो विभाषा वर्तमाने इच्छार्थेभ्यो विभाषा वर्तमाने इच्छार्थेभ्यो विभाषा वर्तमाने सम्प्रति नानाभिः पाठयति अन्ततो विहान् विधिनिमन्त्रणामन्त्रणाधीष्ट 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 सम्प्रश्नप्रार्थनेषु लिङ् सम्प्रश्नप्रार्थनेषु लिङ् सम्प्रश्नप्रार्थनेषु लिङ् लोट्च लोट्च प्रैषाति सर्गप्राप्तकालेषु प्रैषाति सर्गप्राप्तकालेषु प्रैषाति सर्गप्राप्तकालेषु कृत्याश्च कृत्याश्च लिङ्चोर्ध्वमौहूर्तिके लिङ्चोर्ध्वमौहूर्तिके मेलोट् स्मेलोट् अधीष्टे च अधीष्टे च कालसमयवेलासु तुमुन् कालसमयवेलासु तुमुन् कालसमयवेलासु तुमुन् लिङ् यदि लिङ् यदि अर्हे कृत्यतृचश्च अर्हे कृत्यतृचश्च आवश्यकाधमर्ण्ययोः आवश्यकाधमर्ण्ययोः निनिः आवश्यकाधमर्ण्ययोर्निनिः आवश्यकाधमर्ण्ययोर्निनिः आवश्यक आधमर्ण्ययोर्निनिः आधमर्ण्ययोर्निनिः कृत्याश्च शकिलिञ्च शकिलिञ्च आशिषिलिङ्लोटौ आशिषिलिङ्लोटौ तिक्तौ च संज्ञायाम् तिक्तौ च संज्ञायाम् एकवारं तिक्तौ च संज्ञायाम्
तिच्क्तौ च संज्ञायां माङिलुङ् माङिलुङ् मोत्तरे लञ्च स्मोत्तरे लञ्च उणादय इङो निवास उणादय इङो निवास व्यधजपोरपघन व्यधजपोरपघन इच्छाहलश्च इच्छाहलश्च वोटाप्योर्विधि षोडश वोताप्योर्विधि षोडश वोटाप्योर्विधि षोडश वोताप्योर्विधि षोडश इति पाणिनीय अष्ट पाणिनीय सूत्रपाठ इति पाणिनीय सूत्रपाठे इति पाणिनीय सूत्रपाठे तृतीयाध्याये तृतीयः पादः तृतीयाध्याये तृतीयः पादः सम्यक् उक्तं विहान् नमना भगिनी अपि सम्यक् पाठयति अतीव सम्यक् पाठयति सो एवं तत्र इदानीम् अभ्यासः अमोघ इदानीम् अभ्यासम् अनुवर्तयतु अस्तु धन्यवादः भवान् अभ्यासं कारयतु Those who would like to chant third adhyaya, third pada, kindly raise your hand. आदौ ये पूर्वस्यां कक्षायां नोक्तवन्तः कृपया हस्तम् उन्नयन्तु. First, I would like to ask those who have not got a chance in the previous classes. Padmavati पद्मावती सन्दाय वदतु अस्तु वदतु सम्यक् न अभ्यासं न कृतवती इति बहिः अस्मि कर्तुं प्रयत्नं करोमि वक्तुं प्रयत्नम् अथ पाणिनीयसूत्रपाठे तृतीयाध्याये तृतीयः पादः उणादयो बहुलं भूतेऽपि दृश्यन्ते भविष्यति गम्यादयः यावत् पुरा निपातयोर्लुट् लुट् विभाषा कदा कह्योर्हो एकं क्षणं भगिनि पूर्वस्मिन् सूत्रे यावत् पुरा निपातयोर्लट् लट् यावत् पुरा निपातयोर्लट् यावत् पुरा निपातयोर्लट् विभाषा कदा कह्योर्ः कर्ह्योः तत्र एतादृश संयुक्ताक्षरे स्मर्तव्यं रेफेण सह यदा यदा संयुक्ताक्षरं भवति तत्र रेफेण सह इदानीम् अत्र हकारः अस्ति इति मन्यन्ताम् तत्र एवं लिख्यते हकारस्य उपरि लिख्यते परं रेफस्य उच्चारणम् आदौ यतोहि रेफेण सह एवमस्ति चेदेव उपरि तत्र अर्कवत् चिह्नं स्थाप्यते अतः कदा कर्ह्योः रेफस्य उच्चारणम् आदौ कदा कर्ह्योः यदि हकारोत्तरं रेफः अस्ति चेत् अधः लिख्यते अधः एवं चिह्नम् आगच्छति अतः एतत् सर्वे स्मरन्तु अस्तु अग्रे विभाषा कदा कर्ह्योः किं वृत्ते लिप्स्यमानसिद्धौ च लोडर्थलक्षणे च लिङ् चोर्त्व मौहूर्तिके लिङ्चोर्त्वमौहूर्तिके तुमन् नुवोल् क्रियार्थायां भाववचनाश्च अण्कर्मणि च लुट् शेषे च लुटः सद् वा अनद्यतने लुट् पद रुज विषस्पृशो घञ्
श्रुस्थिरे भावे अकर्तरि च कारके संज्ञायां परिमाणाख्यायां सर्वेभ्यः इयश्च उपसर्गे अलम् रुवः। भगिनि, अलम् अलम्, धन्यवादः। अपराजिता भगिनि वदतु। इनश्च उपसर्गेरुवः समी यद्रुदुवः श्रीणीभुवोऽनुपसर्गे वौक्षुश्रुवः अवोदोर्नियः प्रेदृस्तुस्रुवः निरभ्योः पूल्वोः उन्योर्ग्रह कृधान्ये यज्ञे समिस्तुवः प्रेस्त्रो यज्ञे प्रथने वावशब्दे छन्दोनाम्नि च उदिग्रहः समिमुष्टौ परिण्योर्नीणोद्यूताभ्रेषयोः परावनुपात्यय इणः व्युपयोष्येतेः पर्याये हस्तादाने चेरस्तेये निवासचिति शरीरोपसमाधानेष्वादेश्च कः। अलम् भगिनि, धन्यवादः। श्रीरञ्जनी भगिनि नमस्कारः। नमस्कारः। संगे तारद तारद येर् संगे नोत्तारर् तारदर्ये तारदर्ये एकं संगे तत्र नोत्तारदर्ये सङ्घे चानौत्तर त इत्यत्र दीर्घः नास्ति। चानौत्तराधर्ये संगे चानोत्तरादर्ये कर्म व्यतिहारेण स्त्रियाम् अभिविधौ भाव इणु आक्रोशे वन्वयोर्ग्रहः प्रेलिप्सायां परौ यज्ञे नववृधान्ये उदिश्रयति यौ टिपून् ध्रुवः विभाषाङि रुप्लुवोः अवेग्रहो वर्षप्रतिबन्धे प्रेवणिजां दशमौ च वृणोतेराच्छादने परौ भुवो वज्ञाने ये रच्च ऋधोरप् ग्रहवृद् ये रच् ऋधोरप् गृहवृधृनिश्च गमश्च एकं क्षणं भगिनि, एकं ऋदोरप् पुनश्च ग्रहवृधृनिश्चिगमश्च ऋद्रोरप् ग्रहवृधृनिश्चिगमश्च उपसर्गेदः नौनश्च व्यगजपरोनुपसर्गे स्वनः व्यजपोरनुपसर्गे व्यजजपोरनुपसर्गे व्यदजपोरनुपसर्गे स्वनः धन्यवादः। अलम् भगिनि, श्रीरञ्जनी भगिनि अलम्, धन्यवादः। धन्यवादः। सम्यक् उक्तम्। नेक्स्ट् भवानी सुब्रह्मण्यन्। आं महोदय, नमस्ते, हरि ओम्। नमस्कारः। प्रथमवारं शृण्वन्ती अस्मि, परन्तु अभ्यासं
न कृतवती दृष्ट्वा वक्तुं प्रयत्नं करोमि मम प्रथमवारमस्ति अवश्यं वदतु भगिनि। आम् व्यधजनो क्षम्यतां व्यधजपोनु रनु उपसर्गे स्वनहसोर्वा यमसमुप निविशु च नौ गदनदपटस्वनः क्वणो वीणायां च नित्यं पणः परिमाणे मदोनुपसर्गे प्रथमसम्पदौ हर्षे समुदोरजः सम्मदौ क्षम्यतां प्रमदसम्मदौ हर्षे समुदोरजः पशुषुः क्षम्यतां पशुषु अक्षेषु ग्लहः प्रजने सर्तेः सम्प्रसारणं च नभ्युपविशु आङि युद्धे निपानमाहावः भावेनुपसर्गस्य हनश्च वदः मूर्तौ घनः अन्तर्घनो देशे अघारकदेशे प्रगणश्च गारैकदेशे क्षम्यताम् अघारैकदेशे प्रगाणश्च उद्घनोत्याधानम् अपगनो धन्यवादः महोदय। धन्यवादः। गोदा भगिनी। अपघनोऽङ्गं करणेयो विदृशो स्तम्भे कच परौघः सङ्घौद्घौ गणप्रशंसयोः निघो निमितं द्वितः त्रिः तोथुच् यजया च यदविच्छपोनन् भोक्तिः कर्मण्यधिकरणे च स्त्रियां क्तिं पचो भावे मन्त्रे वृषेशपचमनविदभूवीरा उदात्तः ऊति यूति जूति साति हेति कीर्तयश्च व्रजयजोर्भावे क्यप् संज्ञायां समजनिषद निपतमनविद श्विं शीं भृङ्नः कृञश्च च इच्छा अप्रत्यया। धन्यवादः। एकं निवेदनम्, if you are not chanting, that is, if you are not asked to chant, kindly don't unmute the option. Don't click on the unmute option, so that if you unmute and speak along with one who is speaking, there will be a confusion and there will be some disturbances. Dhanyavadah. Now, anyone else who would like to chant, who have not chanted in the previous weeks? No one else is willing to chant. Okay. So, Balakshmi Bhagini. नमस्कारः आचार्य। नमस्कारः। अहं ह्यस्तनकक्षायां 20तमसूत्रपर्यन्तं पठितवती। एवं वा? अस्तु, तर्हि 21तः पृच्छामि एकं शतं। विजय सिंह महोदय। जी जी नमो नमः। नमस्कारः। अथ पाणिनीयसूत्रपाठे तृतीयाध्याये तृतीयपादः उणादयो बहुलं भूतेऽपि दृश्यन्ते भविष्यति गम्यादयः यावत् पुरा निपात्योर्लट् विभाषा कदा कर्ह्यो किं वृत्ते विप्सायां कर्ह्योः इति नास्ति। कर् र हकारः केवलं हकारः, अनन्तरं यकारः अस्ति। कर्ह्यो। कदा कर्ह्योः। विभाषा कदा कर्ह्यो। कर्ह्योः इति नास्ति।
यू डोंट जी, हैव अकार, इधर अकार के सामने अकार स्वर ना जो अ है वो नहीं है। कदा हाँ कर ह्योः कर्ह्यो ह्यः विभाषा ह्यः कदा हर्यो इति यथा वदामः विभाषा कदा कर्हयो कर्ह्यो कर्ह्योः। कर्ह्यो किं हाँ वृत्ते लिप्सायां लिप्स्यमानसिद्धौ च लोडर्थे लक्षणे च लिङ् चोर्ध्वमौर्तिके तुमुन् लवणौ क्रियायां क्रिया अर्थायां भाववचनाश्च अण्कर्मणि च लिट् शेषे च लिट् सद्वा अनद्यतने लृटस्सद्वा लिटस् सद्वा अनद्यतने लृटस्सद्वा लिटस् सद्वा अनद्यतने लुट् पदरुज विस्पृश्योघ्य श्रीस्थिरे भावे अकर्तरी चाकार के संज्ञायां परिमाणाख्यायां सर्वेभ्य इङ्गश्च उपसर्गे अलम् रुवः अलम् अलम् धन्यवादाः सम्यक् उक्तम्। सुब्बलक्ष्मी भगिनी परिमाणाख्यायां सर्वेभ्यः इङ्गश्च उपसर्गेरुवः समियुद्रुदुवः श्रीणीभुवोनुपसर्गे वौक्षुश्रुवः अवोदोर्नियः प्रेदृस्तुस्रुवः निरभ्योपूल्वोः उन्योर्ग्रहः ग्रहः नास्ति खलु महोदय तत्र उन्योर्ग्रह क्रूधान्ये यज्ञे समिस्तुवः प्रेस्त्रो यज्ञे प्रथने वावशब्दे छन्दोनाम्नि च उदिग्रहः समिमुष्टौ परिण्योर्नीणोर्द्यूताभ्रेषयोः परावनुपात्यय इणः व्युपयोष्येते पर्याये हस्तादाने चेरस्ते पर्याये व्युपयोष्येते पर्याये हस्तादाने चेरस्तेः निवासचितिशरीरोपसमाधानेष्वादेश्च कः सङ्घे चानौ धन्यवादः महोदय। अनुराधा भगिनी नमस्कार आचार्य। नमस्कारः। कुत्र संघे चानोत्तराधर्ये कर्म व्यतिहारेण स्त्रियाम् अभिविधौ भाव ईनुण आक्रोशे वन्योर्ग्रहः प्रेलिप्सायां परौ यज्ञे नौ वृधान्ये उदिश्रेति यौति पूद्रुवः। स्क्रोल करो तो आचार्य। विभाषांगी रूप्लुवोः अवेग्रहो वर्ष प्रतिबंधे प्रेवणिजां रश्मौ च वृणोतेराच्छादने परौ भ्रुवो वज्ञाने एरच् रुदो रप। स्क्रोल करो तो आचार्य। ग्रह वृदु तत्र ऋदोरप् ऋकारः दीर्घः दीर्घः रुदोरप् ग्रह वृद्रु निश्चिगमश्च उपसर्गे दः णौ न च व्यधज पोरनुपसर्गे। अलम् भगिनी धन्यवादः। सोनिया भगिनी नमस्कारः। नमस्कारः। उपसर्गेदः नौ न च व्यधजपोरनुपसर्गे स्वनः सोर्वा
यमस्समुपनिविषु च नौगदनदपाठस्वनः क्व नो वीणायाञ्च नित्यं पनः परिमाणे मदोनुपसर्गे प्रमदसम्मदौ हर्षे समुदोरजः पशुषु अक्षेषु ग्लहः प्रजने सर्तेः ह्वः सम्प्रसारणं चन्यभ्युपविषु आनियुद्धे निपानमाहावः भावेनुपसर्गस्य हनश्च वधः मूर्तौ खनः अन्तर्घनो देशे अगारैकदेशे प्रघन्नश्च अगारैकदेशे प्रघाणः प्रघानश्च अगारैकदेशे प्रघानश्च दीर्घ प्रघानश्च पुनः पूर्णं सूत्रं वदतु। अगारैकदेशे प्रघानश्च तावदेव सम्यक्। उत्खनोत्याधानम् अपघनो धन्यवादः। सम्यक्। सुजाता भगिनी। नमस्ते महोदय। नमस्कारः। अपघनोऽङ्गं करणे यो विदृशु स्तम्भे कच परौघः उपघ्न आश्रये सङ्घोद्गौ गणप्रशंसयोः निघो निमितं द्वितक्त्रिः त्वितोत्थुच यजया च यत विच्च प्रच्च रक्षो नञ् तपोनन उपसर्गे गौह्किः कर्मण्यधिकरणे च स्त्रियाङ्क्तिन् स्तागापापचो भावे मन्त्रे व्रशेषपचमन विदभूवीरा उदात्तः। एकं क्षणं भगिनि, पुनः वदतु। मन्त्रे वृषेशपचमन विदभूवीरा उदात्तः। ऊति यूति जूति साति हेति कीर्तयश्च व्रज यजोर्भावे क्यप संज्ञायां समजनिषद निपतमन विदशुं शीं ब्रैणः क्रियश्च च इच्छा। सम्यक्। धन्यवादः। We'll end today's class with this. सर्वेभ्यः धन्यवादाः। यथा महोदयैः सूचितम् अग्रिमसप्ताहे महोदयाः अहं च न भविष्यावः। नमना भगिनी will be taking the classes for next 2 weeks. सर्वेभ्यः धन्यवादाः। पुनः मेलिष्यामः। येनाक्षरसमाम्नायतिगम्य महेश्वरात् यत्स्नो व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। लोकाः समस्ताः सुखिनो भवन्तु। नमस्कारः। धन्यवादः। धन्यवादः महोदय। राम राम, शुभदिनम्।